नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। क्षेत्रीय शिक्षक प्रशिक्षण प्रवेश परीक्षा जून मासे भविष्यति। प्रादेशिक शैक्षिक संस्थासु प्रचलितस्य शैक्षणिकवर्षस्य शिक्षकशिक्षायाः पञ्जीकरणस्य अधिसूचना प्रकाशिता अस्ति। अस्य कृते राष्ट्रीय शैक्षिक संशोधन प्रशिक्षण परिषदः एक प्रवेशपरीक्षा क्रियते। मे मासस्य 31 दिनाङ्कपर्यन्तम् आवेदनपत्राणि ऑनलाइन रूपेण प्रस्तूयन्ते। प्रवेशपत्रं 10 जूनतः जालपुटे उपलभ्यते। परीक्षा जून मासस्य 16 दिनाङ्के भविष्यति। जुलै मासस्य 10 दिनाङ्के बीएड एमएड इत्येतयोः परिणामः प्रकाशितः भविष्यति। ओएसएसएससी शिक्षकपदानां पञ्जीकरणतिथिः पुनः परिवर्तिता। विभिन्नेषु जिला कार्यकर्तृषु 29,620 शिक्षकपदेषु ऑनलाइन पञ्जीकरणस्य विषये महती वार्ता अस्ति। यदा पूर्वम् एकवारम् ऑनलाइन पञ्जीकरणस्य तिथिः परिवर्तिता आसीत्, अधुना पुनः उक्ततिथिः स्थानान्तरिता अस्ति। प्रारम्भे एप्रिल मासात् आरभ्य ऑनलाइन पञ्जीकरणं 25 दिनाङ्के समाप्तं भवितुम् अर्हति स्म। ततः मे मासात् आरभ्य 25 दिनाङ्के समाप्तं कर्तुं निर्णयः अभवत्। अधुना पञ्जीकरणस्य अन्तिमतिथिः जुलै मासस्य 7 दिनाङ्कः भवति। ह्यः सायम् उत्तापे किञ्चित् परिवर्तनम् अभवत्। ह्यः दिनं यावत् उत्तापे परिवर्तनं नासीत्, परन्तु सायं जनाः आश्वस्तम् अनुभूयन्ते स्म। राज्यस्य केषुचित् स्थानेषु कालवैशाखी वर्षाः सूचना मौसम विभागेन प्रदत्ता आसीत्। ह्यः रात्रौ बहुजिल्लासु वर्षा अभवत्, अतः जनाः ग्रीष्मतः किञ्चित् शान्तिः प्राप्नुवन्ति स्म। अद्य उत्तापे किञ्चित् परिवर्तनं भविष्यति इति सूचना अस्ति। एप्रिल मासे जीएसटी संग्रहे सर्वोच्चः अभिलेखः। अस्मिन् वर्षे एप्रिल मासे जीएसटी संग्रहणस्य नूतनः अभिलेखः। 24,200 वर्षस्य एप्रिल मासे 2.1 लक्षकोटिरूप्यकाणां कृते जीएसटी संग्रहः अभवत्। गत एप्रिल 23,200 वर्षे अधिकतमं जीएसटी शुल्कं 1 आसीत्, 87 लक्षकोटिरूप्यकाणि आसीत्। ततः अस्मिन् वर्षे परिवर्त्य अभिलेखं निर्मितवान्। सूचनानुसारं गत फेब्रुवारी मासे ओडिशातः अधिकतमं जीएसटी संग्रहणं कृतम्। गधूमचूर्णस्य मूल्यं 800, रटिकायाः मूल्यं 25 रूप्यकाणि। पाकिस्ताने वित्तीयव्यवस्थायाः पुनः दुर्गतिः अभवत्, यस्य कारणेन आवश्यकवस्तूनां मूल्यानि आकाशगतिम् अवाप्तवन्तः। पिष्टस्य, रटिकायाः इत्यादीनां खाद्यपदार्थानां मूल्यम् एतावत् वर्धितम् अस्ति यत् सामान्यजनानां कृते तस्य क्रयं कठिनम् अस्ति। कराचीनगरस्य एकस्य लघु आपणः स्वामिनः मते पाकिस्ताने खाद्यपदार्थानां मूल्यं निरन्तरं वर्धमानं वर्तते। स्मार्ट 3 जलमग्न नौकाविरोधी क्षेपणास्त्रस्य सफल परीक्षणम्। स्मार्ट 3 जलमग्न नौकाविरोधी क्षेपणास्त्रस्य चान्दिपुर डीआरडीओ धामरा अधीनस्थ बालेश्वर मण्डलस्य अब्दुल कलाम द्वीपात् सफलतया परीक्षणं कृतम्। ह्यः प्रातः 35:08 वादने तस्य परीक्षणं कृतम् इति सूचना अस्ति। डीआरडीओ इत्यनेन विकसितस्य अस्य क्षेपणास्त्रस्य व्याप्तिः 34,600 किलोमीटर सर्वेषां शत्रुलक्ष्याणां नाशं कर्तुं समर्थः इति ज्ञापितम्। भारतीय रेलविभागस्य गुरुत्वपूर्णः निष्पत्तिः। यदि रेलस्थानके अथवा तस्य परिसरे कोऽपि दुर्घटना भवति तथा च व्यक्तिः असुस्थः भवति, तर्हि भारतीय रेलविभागः तस्य चिकित्सायाः पालनं करिष्यति। यदि रेलस्थानकस्य समीपे किमपि रेलयानस्य पत्रं भवतु न वा, तस्य व्यक्तेः तत्क्षणं चिकित्सां कर्तुं प्राथमिकता भविष्यति। एतादृशः निष्पत्तिः भारतीय रेलविभागेन गृहीतः अस्ति। बॉलीवुड अभिनेता सलमान खानस्य गृहे गोलिकाण्डस्य घटना। बॉलीवुड अभिनेता सलमान खानस्य गृहे गोलिकाण्ड प्रसंगे एका महती सूचना प्रकाशिता अस्ति। अस्मिन् प्रकरणे अभियुक्तः अनुज थापनः जेल मध्ये आत्महत्या प्रयासं कृतवान्। तस्य स्थितिः गम्भीरा आसीत्, तस्मात् सः समीपस्थे चिकित्सालये प्रवेशितः। तत्रैव चिकित्सां कुर्वन् मृतः इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।